ध्येयमन्त्रं वदामः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा। ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं। वन्दे संस्कृतमातरम्। नमस्कारः महोदय। स्वागतं सर्वेषाम्। इदानीं पुटसङ्ख्या अस्ति 159 पेज् नम्बर्, तद् वयं पठामः। तृतीयः श्लोकः। दारको यातुधानानां तारको भववारिधेः पालको जीवजातस्य नायको जयताद् हरिः इति। तत्र सर्वत्र सन्धिः कुत्रापि नास्ति, अन्तिमपदे एव जयतात् हरिः इति शब्दः अस्ति। तत्र एकत्रैव सन्धिविच्छेदः करणीयः। हरिः जयतात् नाम हरेः कीर्तिः प्रशंसा सर्वत्र व्यापृतं भवतु इति भगवतः गुणकीर्तनं वयं कुर्मः। कथं कीदृशः सः अस्ति इत्युक्ते सः वर्णनं करोति। यातुधानानां दारकः। यातुधानः इत्युक्ते राक्षसाः इत्यर्थः। ये राक्षसाः सन्ति तस्य व्युत्पत्तिं वदामि। यातूनि रक्षांसि दधाति पुष्णाति इत्यर्थः। राक्षसः इत्यर्थः नाम रक्षांसि दधाति पुष्णाति इति अस्ति। नाम ये राक्षसाः सन्ति तेषां दारकः विदारकः इति वयं वदामः। వాళ్ళు చీల్చి చెండాడేవాడు इत्यर्थः नाम संहारकः इति भावः। तत्र दारकः इति दार द्रु धातुः खलु। द्रु एकवारं दारकः इत्यस्य दारयति नाशयति इत्यर्थः। दारयति दारयतः दारयन्ति इति धातुः। तस्मात् कः प्रत्ययः अस्ति अत्र दारकः इत्यत्र? नुवुल् प्रत्ययः। समीचीनम्। अका इत्यस्य नुवुल्, अना अस्ति चेत् ल्युट् इति स्मरणीयः। यातुधानानां राक्षसां संहारकः विनाशकः भववारिधेः तारकः। इदानीं दारयति इति दारकः। तर्हि तारकः इत्यस्य कः अर्थः? त्रायते तारयति इति तारयति। एतद् भवसागरमस्ति नाम संसारः इति सागरः अस्ति। तं सागरं तारयति दाटिस्ताडु इत्यर्थः। तारयति इति तारकः। अत्रापि नुवुल् प्रत्ययः अस्ति। अग्रे पालकः जीवजातस्य। पालयति इति पालकः। व्युत्पत्तिः वक्तव्या अस्ति। दारयति इति दारकः, तारयति इति तारकः, पालयति इति पालकः। कस्य पालकः अस्ति? సంపూర్ణ జీవజాతస్య ఈ ప్రాణులన్నింటి యొక్క పాలకుడు. జీవజాతములు అంటే ప్రాణము కలిగినవన్నీ ఇత్యర్థः. జీవజాతస్య సంపూర్ణస్యాపి పాలకः. నాయయతి ఇది నాయకः. మనల్ని ముందరుండి నడిపించేవాడు ఇది నాయకः. తాదృశः నాయకः హరిः జయతాత్. सर्वत्र तस्य जयः भवतु नाम तस्य गुणकीर्तनं भवतु इति तात्पर्यं। यथा वयं भारतमाता की जय, महाराजा की जय इति वयं वदामः, सः अत्र भावः। ज्येष्ठः भगवत्स्वरूपः अस्ति, तस्य जयः भवतु, कीर्तिः सर्वत्र प्रसरितः भवतु इति भावः। तर्हि अत्र नुवुल् प्रत्ययान्तरूपाणि कानि कानि सन्ति? कति सन्ति? चत्वारः शब्दाः। पदानि चेत् चत्वारि पदानि। कानि कानि? दारकः, तारकः, पालकः, नायकः। अग्रे
कारको जीववृन्दस्य, दायको सर्वसंपदां, सर्जको गुणगुम्फानां, रक्षको जयतात् हरिः। జీవవృందస్య, జీవ సమూహస్య, ఈ ప్రాణులన్నింటినీ జీవవృందం సమూహము అంటాం. తస్య కారయిత, కారయతి ఇది కారకః. అంటే వీటన్నింటికి, ఈ జీవజాతులన్నింటికీ కూడా సృష్టికి కారణమైన వాడు, అంటే మనమందరం పుట్టుకకు కారకుడైనటువంటి వాడు ఇత్యర్థ. జీవవృందస్య ఏతస్య कारकः. कारकः इत्यस्य अर्थः भवति कारयति इति कारकः. यदा धारयति इति धारकः तथा. दायकः, दापयति इति दायकः. किं दापयति, అక్కడ పకారం వస్తుంది. దదాతి అనే దానికి దాపయతి, ఇప్పించేటువంటి వాడు. అంటే మనకి సర్వసంపదాం దాయకః, సంపదలన్నింటినీ సృష్టించేవాడు, ఇచ్చేటువంటి వ్యక్తి ఇత్యర్థ. दायकः इत्यस्य व्युत्पत्तिः कथं भवति? अर्थः दापयति इति दायकः. दापयति, दापयतः, दापयन्ति इति वर्तमानकाले तस्मिन् अर्थे कर्तृर्थे अत्र नूल् प्रत्ययः सम्यक्. सर्जको गुणगुम्फानाम्, उत्तमगुणानाम्, अस्मासु गुणसमूहानां, गुम्फः इत्युक्ते गुम्पु, समूहम्, अस्मासु उत्तमगुणाः, परोपकारः, भक्तिः, श्रद्धा इत्यादीनां गुणगुम्फानां सर्जकः. इत्युक्ते वयम् उत्तमकार्याणि कुर्वन्तः स्मः इत्युक्ते तत्र कारणभूतः अस्ति साक्षात् हरिः, विष्णुः, शिवः. गुणगुम्फानां सर्जकः अस्ति, पुनः सः रक्षकः अस्ति. सर्वेषां प्राणिनामपि अस्माकं रक्षकः अस्ति. तादृशः हरः जयता. पूर्वतनश्लोके हरिः इत्युक्ते विष्णुः, हरः इत्युक्ते शिवः इत्यर्थः. तर्हि अत्र नूल् प्रत्ययन्तरूपाणि कति सन्ति? चत्वारि शब्दानि सन्ति. चत्वारः शब्दाः. शब्दशब्दः पुंलिङ्गे, चत्वारः शब्दाः. पदं चेत् नपुंसकलिङ्गे, चत्वारि पदानि. कारकः, दायकः, सर्जकः, रक्षकः. पाठकः सर्वविद्यानां, पाठयति इति पाठकः. పాఠము చెప్పేవాడు, విద్యను నేర్పించేవాడు. కం సర్వవిద్యానామపి పాఠకः. దాయకో గుణసంపదః, గుణసంపదలను ఇచ్చేటువంటి వ్యక్తి దాయకः. దాపయతి ఇది దాయకः. పావకः సర్వదోషాణం, సర్వదోషాన్ పావయతి, కడిగి వేసేటువంటి వాడు. అంటే మనలో ఉన్నటువంటి దోషాలు ఏవైతే ఉన్నాయో వాటిని మార్జనం చేసేవాడు, శుభ్రం చేసేవాడు. పావయతి, పూంగ్ పవనే ఇది ధాతుః, తస్య రూపం భవతి పావయతి, పావయతః, పావయంతి. పావకः సర్వదోషాణం, వాహకः జయతాత్ గురుః, అస్మాన్ ఉత్తమ మార్గే వాహయతి, నడిపించేవాడు, ముందరికి తీసుకువెళ్ళేవాడు. వాహకో జయతాత్ గురుః, అస్మాకం గురుః సర్వదా జయః భవతు, తస్య గుణకీర్తనం భవతు ఇత్యర్థः. అత్రాపి కతి శబ్దాः सन्ति? లిట్టంత శబ్ద చత్వారः. పాఠకः, దాయకः, పావకः, వాహకः. पावकः, वाहकः. पुनः अहं वदन् अस्मि, कृपया ये परीक्षां लिखन्ति ते सम्यक् उत्साहेन वदन्तु. एकसप्ताहाभ्यन्तरे परीक्षा अस्ति, तत् स्मृत्वा ते वदन्तु. अन्ये सर्वेपि शृण्वन्तु इति प्रार्थना. अस्तु, इदानीं पञ्चश्लोकान् वयं पठितवन्तः. अग्रे सर्वेभ्योऽपि धातुभ्यः नूल् तृच् प्रत्ययो भवतः एव. सर्वेषामपि धातूनां भवतः नूल् तृच् ल्युट् अपि सन्देहः नास्ति. किन्तु कतिचन रूपाणि प्रसिद्धानि, कतिचन रूपाणि अप्रसिद्धानि, प्रयोगे न भवन्ति. अतः प्रयोगः यस्य अधिकतया अस्ति तस्य प्रयोगं वयं कर्तुं शक्नुमः. यस्य प्रयोगः नास्ति तस्य रूपनिर्माणे कोशः, व्याकरणनियमः द्रष्टव्यः.
तर्हि इदानीं पश्यन्तु नि इति धातुः नायकः, रक्ष इति धातुः रक्षकः, पृच्छ इति धातुः प्रच्छकः इति रूपाणि भवन्ति। एवमेव कारकः, नायकः, दायकः सर्वेषामपि धातूनाम् एतानि रूपाणि भवन्ति। अग्रे नेता, रक्षिता, प्रष्टा, श्रोता, दाता इति रूपाणि प्रसिद्धानि भवन्ति। द्वयोः अर्थः समानः। नायकः इस् इक्वल् टु नेता, नेता इस् इक्वल् टु नायकः। नुल् तृच् अनयोः मध्ये भेदः नास्ति, अर्थे रूपे भेदः अस्ति। नायकः इति पुंलिङ्गे, नायिका इति स्त्रीलिङ्गे, रक्षकः रक्षिका, प्रच्छकः प्रच्छिका इति रूपाणि भवन्ति। स्त्रीलिङ्गे तृच् प्रत्ययः नेता नेत्री, रक्षिता रक्षत्री, श्रोता श्रोत्री एवं रूपाणि ईकारान्तरूपाणि भवन्ति इति रूपे भेदः, अर्थे कोऽपि भेदः नास्ति। तर्हि एतत् किमर्थं वदन्नस्ति इत्युक्ते केषाञ्चन धातूनां लुट् प्रत्ययः अप्रसिद्धः, केषाञ्चन धातूनां नुल् अप्रसिद्धः। यथा पश्यन्तु श्रुधातुः श्रोता इति प्रसिद्धं, किन्तु श्रावकः इति रूपमस्ति, भवितुमर्हति, किन्तु अप्रसिद्धं। स्तु स्तोता इति प्रसिद्धं, स्तावकः इति रूपं कुत्रापि प्रयोगे न दृश्यते, अप्रसिद्धमस्ति पदम्। अर्चकः प्रसिद्धमस्ति, वयं तेलुगुभाषायामपि तस्य प्रयोगं कुर्मः। अर्चिता इत्यत्रापि रूपमस्ति, किन्तु प्रयोगः न भवति। पच पाचकः पक्ता, पक्ता इत्यपि रूपमपि व्याकरणदृष्ट्या शुद्धं, किन्तु प्रयोगः नास्ति इति कृत्वा पाचकः इत्यस्य प्रयोगं कुर्मः। नाम नुल् यत्र प्रसिद्धं नुल् प्रयोगं कुर्मः, तृच् यत्र प्रसिद्धं तृच् पदस्य प्रयोगं कुर्मः इति व्यवस्था। द्वयमपि यत्र प्रसिद्धं तद्वयमपि शक्नुमः। यथा नायकः नेता द्वयमपि प्रसिद्धमस्ति, तस्य प्रयोगं वयं कर्तुं शक्नुमः। अतः व्यवहारे ये प्रसिद्धाः तेषामेव अधिकतया प्रयोगः भवतु, अप्रसिद्धानां प्रयोगे अपि न दोषः इति स्मर्तव्यं। दोषः नास्ति, प्रयोगं कर्तुं शक्नुमः, किन्तु तस्य रूपं स्मर्तव्यं भवति। तस्य अपेक्षया प्रादेशिकभाषासु तेलुगुभाषायां वा हिन्दीभाषायां वा अर्चक् नायक इति पदानि प्रसिद्धानि सन्ति, तस्य प्रयोगं कुर्मः चेत् सरलं भवति इति व्यवस्था। अत्र कोऽपि प्रश्नः अस्ति कस्यापि? महोदय, सर्जकः इत्यस्य सः तत्पदं कस्य नुल् प्रत्ययः? सृजति सृजतः सृजन्ति इति निर्माति सृष्टिस्तुन्नाडु इति सृजधातुः। तस्य निच् भवति सर्जयति सर्जयतः सर्जयन्ति। अत्र सृजधातोः रूपमेव सृजकः इति अस्ति खलु। सृजकस्य सर्जकः सर्जयति इत्येव, सर्जयति सर्जयतः सर्जयन्ति इत्यस्य रूपम्। इत्युक्ते सर्वत्र निच् रूपाणि न सन्ति, कुत्रापि क्वचित् मूलधातुः क्वचित् निच् धातुः। सामान्यतया निच् मध्ये सामान्यतया दीर्घः भवति, यदा दारकः तारकः पालकः इति अस्ति, किन्तु सर्जकः तत्र तु निच्चेव अस्ति, किन्तु सर्जकः इति रूपं भवति, दीर्घः न भवति। सृजति सर्जयति, रक्षति रक्षयति इत्येव भवति। यथा पालयति नयति नाययति इति रूपाणि सन्ति, तथा दीर्घः न भवति। सृजति इति सामान्यं, सर्जयति इति निचन्तं, रक्षति रक्षयति इति रूपद्वयमपि ह्रस्वः एव भवति। एतत् किञ्चित् दीर्घह्रस्वयोः मध्ये भेदः ज्ञातव्यः। प्रसाद महोदय प्रश्नं प्राप्तवान्? महोदय, अग्रिमं बिन्दुं पठामः। ल्युट् प्रत्ययः। एतानि वाक्यानि सावधानं पठत। गीतायाः पठनं मम दैनन्दिनं कार्यं। चदवटं
तिनटम् इति तेलुगुभाषायां वयं वदामः, पढायि इति हिन्दीभाषायां भवति। नाम क्रियायाः भावं वदति एतद् लुट् प्रत्ययः। गीतायाः पठनं, गीतं भगवद्गीता चदवटं, चदुतुन्नानु इत्युक्ते वर्तमानकालः, चदवटम् इत्युक्ते भाववाचकः शब्दः, नाम क्रियायाः भावं प्रतिपादयति। एवमेव अस्माभिः संस्कृतस्य रक्षणं करणीयं। देवः साधूनां परित्राणाय रक्षिंचटं कोरकु, क्रिया एव अस्ति रक्षिंचटं कोरकु इति पदं योजयामः। परित्राणाय युगे युगे अवतरति। तस्य गीतस्य श्रवणेन विनटमु वलन विनटमु चेत इति भावः अत्र आगच्छति। तस्य गीतस्य श्रवणेन आनन्दः जातः। भारतीयसंस्कृतेः अध्ययने आसक्ताः बहवः सन्ति। अत्र सर्वत्र स्थूलाक्षरेषु मुद्रितानि पदानि परिशीलयामः। पठनं, रक्षणं, परित्राणं, श्रवणम्, अध्ययनम्, एतानि पदानि वयं तेलुगुभाषायामपि क्वचित् प्रयोगं कुर्मः। रक्षणं तेलुगुपदमपि अस्ति, श्रवणं तेलुगुपदमपि अस्ति, अध्ययनं तेलुगुभाषायामपि अस्ति, कुर्मः प्रतिदिनम्। अत्र अन इति पदं यदस्ति तत् ल्युट् प्रत्ययस्य रूपम् इति वयं स्मरामः। एते ल्युट् प्रत्ययान्ताः शब्दाः। धातोः भावार्थे अयं प्रत्ययः भवति। नाम धातोः या क्रिया अस्ति क्रियां बोधयति। चदवटं, तिनटं, विनटम् इत्यादि क्रियां बोधयति। अत्र अना इति आदेशः भवति। नुवुल् ल्युट् इत्यत्र अना इति आगच्छति। यथा नुवुल् इत्यत्र अक आगतं, ल्युट् मध्ये अना इति भवति। अतः यत्र ल्युट् प्रत्ययः तत्र सर्वत्रापि अना इति श्रूयते। एवं ल्युट् प्रत्ययम् अभिज्ञातुं शक्नुमः। यत्र यत्र अना अना इति रूपं दृश्यते तत्र ल्युट् प्रत्ययः अस्ति इति निर्णयं कुर्मः। 99%, 1% शब्देषु भिन्नरूपाणि अपि भवितुम् अर्हन्ति। गुणः तत्र णिच् नास्ति, अना नास्ति, इ उ अस्ति। तादृशशब्दाः अपि सन्ति केचन, 1%। किन्तु क्रियापूर्वपदमस्ति, क्रियायाम् अना इति आगतं तर्हि अवश्यं तद् ल्युटन्तं पदम्। అంటే ధాతువు ముందర ఉండి తర్వాత అనా ఉంటే అక్కడ ల్యుట్ ప్రత్యయమే అని నిస్సందేహంగా మనం చెప్పుకోవచ్చు. తత్ ప్రత్యయాంతః శబ్దः సర్వదా నపుంసకలింగः భవతి. క్రియాం బోధయతి, భావం బోధయతి इति कारणेन सर्वत्र नपुंसकलिङ्गे तस्य प्रयोगः. यथा पठ पठनं, रक्षति रक्षणं, शृणोति श्रवणं करोति, स्थापयति स्थापनं करोति, परिशीलयति परिशीलनं करोति, पश्यति दर्शनं करोति इति रूपाणि भवन्ति. अत्र उदाहरणमाश्रित्य वयं किञ्चित् अभ्यासं कुर्मः. स्मरति स्मरणं, स्तौति स्तवनं स्तवनं, गच्छति गमनं गमनं, क्रीडति क्रीडनं क्रीडनं तरति तरणं वक्ति वचनं वचनं वचनं, वदति इत्युक्ते वदनम् इति भवति, वक्ति वचनं, समीचीनं. चिन्तयति चिन्तनं अपहरति अपहरणम् उत्तिष्ठति इत्यस्य उत्थानं इति रूपं भवति. तत् स्मरामः. विशेषधातुः एषः. अत्र मूलधातुः स्था, तत्र सकारः तकाररूपेण परिवर्तितः भवति, उत्थानम् इति रूपं भवति. परिवेशयति परिवेशनं परिवेशनम्, उद्धरति उद्धरणम् उद्धरणम् इति वा पदं. सम्यक्. तर्हि अत्र वयम् अभ्यासं पूरयामः रिक्तस्थानम्. एवमेव अत्र उपसर्गसहितरूपाणामपि अभ्यासः क्रियते. परित्रायते इति पदे परि इति उपसर्गः अस्ति, त्रै इति धातुः, तस्य ल्युट् प्रत्यये परित्राणम् इति भवति.
तर्हि दर्शनमित्यत्र कथं विच्छेदः? पश्यति दृश्य मूलधातु दृश् धातुमेव लेखनीयं, पश्य इति न लेखनीयं। दृश् मूलधातुः दृश् पश्य इति दृश् धातुः नास्ति संस्कृते। धातुः दृश्, दृश् प्लस् ल्युट् इति न लेखनीयं। पश्यति इति महोदय। दृश् मूलधातुः लिट् प्रत्यय योजनेन दर्शनम् इति भवति महोदय। सम्यक्। दानं दा धातुः धातु दा धातुः। इदानीम् अत्र रूपं तालं। लेखनीयं। हरि ओम्। फस्ट् फिल् इन् द ब्लाङ्क्स् मध्ये रूपं लेखनीयं। परित्रायते। ददाति महोदय। एकवारम् अहं वदामि, भवतां त्वरा मास्तु किञ्चित्। अहं यदा वदामि तदा शृण्वन्तु, प्रश्नं करोमि, भवन्तः वदन्तु। दर्शनमित्यत्र प्रथमरिक्तस्थाने पश्यति इति लेखनीयम्। अनन्तरं दृश् धातुः, अनन्तरं लिट् अत्र अना इति लेखनीयं। दर्शनम्। एवमेव दानम् इत्यत्र रूपं भवति ददाति, अनन्तरं दा धातुः, अनन्तरमस्ति लिट्, अत्र आवरणे अना इति भवति, दानम् इति भवति। इदानीम् आराधनम् इत्यस्य एकः वदतु कोऽपि। आराधयति। आम्। दा धातुः। आ इति उपसर्गः प्रथमम्। आ उपसर्गपूर्वक दा धातुः ल्युट् प्रत्यय। राध धातुः खलु। राध धातुः। धनं नास्ति अत्र। आराधनं या एव उपसर्गः। राध धातुः। अनन्तरं तस्य रूपाणि कथं वदामः पश्यामि, तावता वदामि। अन्ये वदन्तु एकवारम्। आराधयति इति महोदय। आराधयति आराधयति इत्येव सत्यम्। इदानीम् अग्रे ध्यानम् इत्यस्य रूपाणि कोऽपि वदतु। ध्यायति ध्यै धातुः प्लस् अण् ध्यानम्। ध्यायते इति रूपं। रूपं किं? ध्यायते इति रूपं करणीयं वर्तमानकाले। सम्यक्। अग्रे प्रयाणम् इत्यस्य रूपं कोऽपि वदतु। प्राग् उपसर्ग प्रथमं वर्तमानकालरूपं याति। प्रयाति। प्रयाति प्राग् उपसर्गपूर्वक या धातुः लुट् प्रत्ययः। समीचीनं। मरणम्। धन्यवादः। म्रियते। म्रियते। मृ धातुः। मृ धातुः लुट् प्रत्ययः। लुट् प्रत्ययः। सन्न्यस्यति रूपं लिखन्तु आवश्यकं चेत्। सन्न्यसनम् इत्यस्य रूपं भवति सन्न्यस्यति। यथा पश्यति दीव्यति अस्ति खलु, तथा सन्न्यस्यति। 4 अक्षराणि भवन्ति। सम् इति उपसर्गः, न्यस इति धातुः, लुट् प्रत्ययः। अग्रे महोदय सम् प्लस् नी प्लस् अस् धातुः खलु महोदय। एकवारं सन्न्यासः इति अस्ति खलु। అందుకని నీ ప్లస్ అస్ ప్లస్ ల్యుట్ కలు మహోదయ। స్యతి హస్తి ఖలు అతః అస్। असधातुः अत्र असधातुः अस्ति। सम् इति उपसर्गः, नि इति उपसर्गः, असभुवि इति धातुः, तस्य सन्न्यस्यति इति रूपं भवति। सम्यक्। अग्रिमं महोदय एकवारं महोदय सन्न्यासम् एकवारं वदतु। सन्न्यस्यति इति रूपं। रूपं किं? संन्यस्यति। संन्यस्यति। सन्न्यस्यति इति रूपं। सम् इति उपसर्गः, महोदय असधातुः, ल्युट् प्रत्ययः। నీ కూడా ఉపసర్గ కదా మహోదయ। సమ్ ఒకటి నీ ఒకటి ఉపసర్గద్వయం।
लिखितवन्तः धन्यवादः महोदय। लिखितवन्तः खलु। अर्पणम् इति धातुः। अर्पणम् इत्यस्य अर्पयति अर्पयति महोदय। अर्पयति इति रूपं। धातुः कः? अर्पि न, रु इति धातुः। रु रु ओ रुच्छति, रुच्छतः, रुच्छन्ति इति धातुः। गच्छति इति अर्थः। अर्पणम् इति निच् मध्ये प्रापयति इत्यर्थः। चेर्पिस्ताडु नाम रुच्यति इत्युक्ते स्वयं गच्छति, अर्पयति इत्युक्ते तत् स्थानं प्रापयति इत्यर्थः। प्रापणम् अथवा समर्पणम् इति भावः भारतद्वयमस्ति। कस्यापि मैक् आन् अस्ति, भवन्तम् उत्तरदानानन्तरं मैक् म्यूट् कुर्वन्ति चेत् ममापि लाभः, बहु कर्णे वेदना भवति मम। अर्पणम् अर्पयति इति रूपं रु धातुः, निच् प्रत्ययः अपि अस्ति, ल्युट् प्रत्ययः अपि अस्ति। तर्हि अर्पणम् इति रूपं भवति। इदानीं कस्यापि सन्देहः अस्ति? स धातोः दा धातोः डुदै लेखनीयम् और दा लेखनीयम्? दा पर्याप्तम्। ओके सर, दा पर्याप्तमस्ति। महोदय, अत्र ध्यानं करोति इति ध्यानं तदैव वा, नो चेत् ध्यानस्य अध्ययनं? तदेव अस्ति। ध्यायते इति वर्तमानकाले तस्य विभज्य प्रयोगं, यथा पठति पठनं करोति तथा ध्यायते ध्यानं करोति, रूपद्वयमपि समानम्। धन्यवादः महोदय। अत्र श्लोकद्वयं दत्तमस्ति। श्लोकद्वये यत्र यत्र क्रिया పని కనబడుతున్నదో అన్ని చోట్ల కూడా కృదంత ప్రత్యయాలు ఉన్నాయి. యథా ఉదాహరణం పశ్యామः. పూర్వం रामतपोवनाभिगमनम्. अत्र रामः प्रथमं किं कृतवान्? अयोध्यां त्यक्त्वा तपोवनं गतवान्. प्रथमं कार्यं तत्. रामायणस्य क्रमं वदति कविः. आदौ अथवा पूर्वं रामतपोवनाभिगमनम्. अत्र अभि इति उपसर्गः, गमनम् इत्यत्र गम् धातुः, लिट् प्रत्ययः. अग्रे द्वितीयं प्रथमस्य हत्वा, हन धातुः, त्वा प्रत्ययः. हत्वा मृगं काञ्चनम्. अत्र काञ्चनमृगः अस्ति, अतः क्रिया नास्ति अत्र. अग्रे क्रिया अस्ति पश्यन्तु. वैदेही हरणम्. अग्रिमं कार्यं किम् अभवत् रामायणे? मृगस्य मारणानन्तरं वैदेह्याः जानक्याः हरणम्, अपहरणम्. अत्र लिट् प्रत्ययः अस्ति. अनन्तरं जटायुमरणं. वैदेहीम् अपहृत्य गच्छन् रावणः जटायुं मारितवान् अस्ति. जटायोः मरणं, जटायुमरणं. ततः परं सः समुद्रतीरं प्राप्तवान्. सुग्रीवः साक्षात् लङ्कां त्यक्त्वा रामं प्राप्तवान् अस्ति. अतः सुग्रीवेन सह सम्भाषणं, सुग्रीवसम्भाषणं, सुग्रीवस्य सम्भाषणं, सुग्रीवसम्भाषणम् इति तत् षष्ठी तत्पुरुषसमासः. अत्र सम् इति उपसर्गः, भाषधातुः, भाषणम् इति लिट् प्रत्ययः. वालीनिग्रहणं, वालिनः निग्रहणम्. अत्र किञ्चित् पाठभेदः कथम् आगतः? वालीनिग्रहणं पूर्वं भवति खलु, अनन्तरं खलु सुग्रीवः अच्छा क्षम्यतां, विभीषणः खलु सः. सुग्रीवेन सह मैत्रीं कृतवान्. आञ्जनेयः अनन्तरं सुग्रीवः द्वाभ्यां सह मैत्रीं कृतवान्. भ्रमः कुत्रचिदास्ति. सुग्रीवेन सह सम्भाषणं, मैत्री, ततः वालीनिग्रहणं. नि इति उपसर्गः, ग्रहधातुः, गृह्णाति, गृह्णीतः, गृह्णन्ति इत्यस्य ग्रहणं. वध इत्यर्थः, संहरणम् इत्येव अर्थः. समुद्रतरणम्. अग्रे समुद्रस्य तरणं. तरति, तरतः, तरन्ति इति धातुः, तत्र लिट् प्रत्ययः. लङ्कापुरी दाहनम्. अत्र समुद्रतरणं कस्य अस्ति श्लोके? रामस्य नास्ति, आञ्जनेयस्य अस्ति अत्र. यतः अग्रे लङ्कापुरी दाहनं. लङ्कापुरीं दाहयति. कः दग्धवान्? आञ्जनेयः. अनन्तरं रामः लङ्कां गतवान्. अतः समुद्रतरणम् इत्युक्ते आञ्जनेयस्य समुद्रतरणम् अथवा आञ्जनेयेन समुद्रतरणम् इत्यपि शक्यते. लङ्कापुरी दाहनं.
దహ ధాతుः దాహయతి కాల్చివేయడం ఇత్యర్థः దాహయతి ఇది దాహనం ఇది లిట్ ప్రత్యయः పశ్చాత్ రావణ కుంభకర్ణ హననం क्रमशः रावणस्य कुम्भकर्णस्य एतेषां सर्वेषां राक्षसानाम् इति सामूहिकार्थम् उक्तवान् अस्ति। अतः प्रथमं कुम्भकर्णमेव यद्यपि मारितवान् सर्वेषां राक्षसानाम् इति समूहे रावणकुम्भकर्णादीनां राक्षसानां हननं हनधातुः हननम् इति लिट् प्रत्ययः एतद्धि रामायणम् इति। अत्र सर्वेपि ल्युडन्तपदानि सन्ति केवलं हत्वा इति क्त्वान्तं पदमस्ति अन्ये सर्वेपि ल्युडन्तशब्दाः सन्ति। द्वितीयमपि श्लोकं समापयामि। आदौ देवकी देवी गर्भजननं देवकी देवी या अस्ति तस्याः गर्भात् जननं गोपीगृहे वर्धनम् अनन्तरं किम् अभवत् वसुदेवस्य गृहं गतवान् तस्य गृहे ते सर्वेपि गोपाः सन्ति नाम गाः पालयन्ति ते गोपालकाः सन्ति यादवाः सन्ति तेषां गृहे वर्धनं मायापूत निजीविता पूतना महोदय जीविता पूतना इति पूतनी इति कथम् आगतम् इति सन्देहः अस्ति। माया पूतन जीवितापहरणं माया राक्षसी पूतना अस्ति तस्याः संहारः जीवित अपहरणं नाम प्राणानां संहरणं जीवितम् इत्यस्य अर्थः प्राणाः तस्य अपहरणं गोवर्धनस्य पर्वतस्य उद्धरणं लेपणम् अत्र उद्धरणशब्दस्य अर्थः अस्ति तेलुगुभाषायाम् उद्धरिंचडम् इत्यर्थः नास्ति पैकी एत्तडम् इत्यर्थः अत्र स्वीकरणीयः नाम सोऽपि अर्थः भवितुमर्हति उद्धरणम् इत्युक्ते ये कष्टे सन्ति तेषाम् उद्धारणमपि अस्ति अत्र उपरि नयनम् इति भावः कंसच्छेदन कौरवादि हननं कंसस्य छेदनं कौरवादीनां हननं कंसच्छेदन कौरवादि हननं कुन्ती प्रजापालनं नाम कंसस्य छेदनं कंसच्छेदनं कौरवादि दहनं कौरवादि हननम् अनयोः समाहारः कंसच्छेदन कौरवादि हननम् अत्र कंसस्य छेदनं षष्ठी कौरवादीनां हननं कौरवादि हननं पुनः षष्ठी अनन्तरं कंसच्छेदन कौरवादि हननम् इति समाहार द्वन्द्वसमासः कुन्ती प्रजापालनं प्रजाशब्दस्य अर्थः कः अत्र सुताः कुन्तीपुत्राणां पालनं संरक्षणं धर्मराज भीम नकुल सहदेवादीनाम् अर्जुनसहितानां पालनं रक्षणम् एतद् भागवतं पुराणकथितं श्रीकृष्णलीलामृतम् इति अत्र पुराणकथितं पुराणेषु कथितम् उक्तम् इत्यर्थः कृतप्रत्ययः अस्ति। तर्हि अत्रापि सर्वत्र ल्युडन्तपदानि सन्ति कथितम् इति एकमेव कृतप्रत्ययान्तं रूपं सम्यक् अत्र कस्यापि प्रश्नः अस्ति एतत् श्लोकद्वये महोदय एतेषु नुळ् प्रत्ययान्तेषु मूलधातुः एककं गमनम् इत्यत्र कः धातुः अस्ति गम् गच्छति गम् मरणं हरणं हृहरणे हरति हरतः हरन्ति मरणं म्रियते म्रियेते म्रियन्ते मरणं हरि ओम् सर्वे सम्भाषणं भाषते भाष्येते भाषन्ते सम्भाषणं निग्रहणम् उक्तवान् खलु नीत् उपसर्गः गृह्णाति गृह्णीतः गृह्णन्ति ग्रहणम् इति गृह्णाति इति धातोः रूपं तरणं तरति तरतः तरन्ति तृ धातुः दाहनं दाहयति दाहयतः दाहयन्ति इति निजन्तं रूपं तस्मात् दाहनमिति रूपम् अनन्तरं हननं हनधातुं जानाति हन्ति हन्तः घ्नन्ति तस्य हननम् इति रूपम् इति प्रथमश्लोकस्य द्वितीयश्लोके जननं जायते इति धातुः तस्य जननम् इति नाम
आत्मनेपदी धातुः तस्य जननमिति रूपं वर्धति वर्धते वर्धेते वर्धन्ते इति धातुः अस्ति आत्मनेपदी रूपं तस्य वर्धनम् इति एवमेव हरति हरतः हरन्ति इत्यस्य हरणम् उद्धरणम् उत् इति उपसर्गः धारणं ध्रुवि धारणे इति धातुः अस्ति उत् धारयति उद्धारयति पैकी एति लेपणं पट्कोवडं उत् उपसर्गः धारयति इति धातु क्रियापदं धारयति धारयतः धारयन्ति इत्यस्य ल्युट् अग्रे छेदनं छिनत्ति इति क्रियापदं छिद् छेदने इति धातुः छिनत्ति इति रूपं तस्य छेदनं भिद भेदनम् इति रूपाणि हननं हन्ति हन्तः ज्ञन्ति पालयति पालयतः पालयन्ति इत्यस्य पालनम् इति ल्युडन्तं रूपम् अनन्तरं कथितं कथयति कथयतः कथयन्ति इति कथधातुः ल्युडन्तं निचन्तं तत्र क्तप्रत्ययः इति क्रमः स्पष्टं वा इत्युक्ते दाहनं धारणं द्वे एव निजन्तानि न पालनं कथयति द्वितीयश्लोके सम्भाषयति सम्भाषणम् इत्यत्र भाषते भाषते इत्यपि चिन्ता नास्ति णिच् नास्ति इत्यपि चिन्ता नास्ति अग्रे वदामि दाहयति इत्यत्र अस्ति अनन्तरम् उद्धारणम् इत्यत्र अस्ति पालनम् इत्यत्र अस्ति कथयति इत्यत्रापि णिजन्तमस्ति महोदय बालः कृष्णः गोवर्धनपर्वतं स्वयं धरति धारणं किमर्थम् अत्र अन्येन तु न धारयति स्वयं धरति अत्र शब्दस्य अर्थः अस्ति धरिंचडमु అని కాదు పైకి ఎత్తడము ఇత్యర్థः तत्र स्वयं गोवर्धनपर्वतः उपरि न गच्छति ఎత్తడము లేవడం వేరు ఎత్తడం వేరు అత్ర ఎత్తడం స్వయం ఉత్తిష్టతి తర్हि तत् सः अर्थः अत्र उद्धारयति इति भवति वस्तुतः ध्रुधातुः धरति धरतः धरन्ति इत्यपि भिन्नमस्ति धारयति धारयतः धारयन्ति इति भिन्नमपि अस्ति नाम स्वार्थे एव णिच् ఎత్తడము పైకి వారిని కష్టాల్లో ఉన్న వారిని కష్టాల నుంచి బయట పెట్టేయడము ఇత్యర్థే ధారయతి ఇది శుద్ధం ధాతు శుద్ధ ధాతువు నిచ్ యద్యపి అస్తి కథయతి మనం అనుకున్నాం కదా కథయతి ఇత్యత్ర నిచ్ అస్తి నిచ్ రహితం రూపం న భవతి చోరయతి నిచ్ రహితం రూపం న భవతి తథైవ అత్ర ధారయతి ఇది ధాతుः పృథక్ अस्ति धरति धरतः धरन्ति पृथक् धारयति धारयतः धारयन्ति धरिంచడము ఇని అర్థం కాదు ఇక్కడ ఎత్తడము ఇత్యర్థः धन्यवादः नाम महोदय रामायणम् इत्यत्र नुळ् प्रत्ययः अस्ति वा नास्ति वा महोदय रामस्य कथा इत्यर्थः अयनम् इत्युक्ते कथा अत्र रामायणम् इत्यत्र अयनम् इत्युक्ते कथा इत्यर्थः रामस्य कथा अत्र लुट् नास्ति अस्तु अग्रे चलामः लुट् प्रत्ययः करणम् अधिकरणम् अनयोः अर्थयोः अपि भवति लुट् प्रत्ययं वयं भावार्थे बहुत्र प्रयोगं कुर्मः 98-99% किन्तु विशेषपरिस्थितिषु करणम् करणम् इत्युक्ते उपकरणं साधनम् इत्यर्थे अधिकरणम् इत्युक्ते आधारः पुनः वदन्नस्मि करणम् इत्युक्ते साधनमिति अधिकरणम् इत्युक्ते आधारः अनि सप्तमी विभक्ति इत्यर्थः तर्हि कथं भवति इत्युक्ते करणार्थे वदति नाशनम् अनेन वस्तुना अथवा अनेन यन्त्रेण सर्वं नाश्यते इति नाशनम् नशिंचडमु इति एकः अर्थः अत्र దీని ద్వారా నశింపబడుతుంది నశింప చేయబడుతుంది అనేటువంటి అర్థంలో కూడా నాశనం అని ఉంటుంది అత్ర నాశనం ఇత్యుక్తే
నశించడానికి కారణమైనటువంటి సాధనం ఇత్యర్థ. అత్ర ల్యుట్ ప్రత్యయ సాధనం కరణమర్థం బోధయతి. యథా జ్ఞాన విజ్ఞాన నాశనం. జ్ఞాన విజ్ఞానముల యొక్క నాశనము అని అర్థం కాదు ఇక్కడ. జ్ఞాన విజ్ఞానములకు నాశనము యొక్క కారణము అహంకారాదిలు ఇత్యర్థ స్వీకరణీయ. తర్హి అత్ర నాశనం ఇత్యుక్తే నశించడం అనేటువంటి క్రియ కాదు, సాధనం. జ్ఞాన విజ్ఞానయోః నాశనస్య యత్ కారణమస్తి తత్ జ్ఞాన విజ్ఞాన నాశనం ఇది శ్లోకస్య భావార్థः. तर्हि ल्युट् प्रत्ययः अत्र करणार्थे अस्ति. द्वितीयं घ्राणम् इति वयं वदामः. मुक्कु मुक्कु भावार्थं नास्ति खलु. घ्रायते अनेन माध्यमेन, नासिका माध्यमेन वयं किं कुर्मः, पुष्पस्य गन्धं घ्रातुं शक्नुमः. దీని ద్వారా వాసన చూడబడుతుంది. వాసన చూడడానికి సాధనం इत्यर्थे घ्राणमिति पदं भवति. अत्र धातुः घ्राधातुः लुट् प्रत्ययः अत्र साधनार्थे अस्ति. अतः घ्राणमित्युक्ते कः अर्थः, घ्राणार्थं यत् साधनं तत्, तस्य व्युत्पत्तिं वदामः. घ्रायते अनेन साधनेन इति घ्राणं. అంటే ఈ రెండు చోట్ల కూడా క్రియ కాదు, వాసన చూడడానికి ఉపకరణము, నాశనం అవడానికి కారణము ఇత్యర్థः అస్తి స్థానత్రయే. స్పష్టమస్తి అత్ర? మహోదయ మరొక్కసారి చెప్పరా? అత్ర ల్యుట్ ప్రత్యయः లోకే సర్వత్ర భావార్థం బోధయతి. భావः ఇత్యుక్తే క్రియ. పఠనం, దర్శనం, లేఖనం, కూర్దనం, దూకడం, తినడం, కూర్చోవడం, లేవడం, ఇవ అత్ర భావः अस्ति. किन्तु క్వచిత్ కరణం. కరణం అంటే సాధనం. నేను ఊరు వెళ్ళాలి. ఊరు వెళ్ళాలంటే దానికి బస్సో, కారో, సైకిలో సాధనాలు అవుతాయి. రాయడానికి పెన్ను కారణం అవుతుంది, సాధనం. అలాగే గాలి పీల్చుకోవడానికి, వాసన చూడడానికి మన ముక్కు సాధనం అవుతుంది. దాన్ని ఘ్రాణం అంటాం. ఘ్రాణం అని ఎందుకని అంటాము అంటే వాసన చూడడానికి ఉపయోగపడేటువంటి శరీర అవయవము. అనేనా ఏతత్ శరీరావయవేన ఘ్రాయతే గంధః ఆఘ్రాయతే ఇది ఘ్రాణం. అంటే వాసన చూడడానికి వినియోగపడేటువంటి సాధనము, అంగము, శరీరావయవము ఇత్యర్థ. అత్ర పఠనం దర్శనం ఇత్యత్ర కేవలం క్రియా, భావः अस्ति. అత్ర ఘ్రాణం ఇత్యుక్తే భావः నాస్తి, సాధనం ఇత్యర్థः. एवमेव नाशनम् इत्यत्र सर्वकार्याणि सर्वपापानि नश्यन्ति, तेषां नाशनं भवति इति सामान्यप्रयोगः अस्ति एव. किन्तु विशेषसन्दर्भे नाश्यते अनेन इति नाशनं అంటే నశింపచేస్తుంది. బాంబులు ఉన్నాయి, అవి ఏం చేస్తాయి, మిగతా వాటిన్నింటికి నాశనం చేసేస్తాయి. నాశనము చేయడం అనేది క్రియ. ఇది నాశనము అంటే నాశనానికి సాధనము ఇత్యర్థ. యథా జ్ఞానస్య విజ్ఞానస్య నాశనార్థం యత్ సాధనమస్తి తద్ జ్ఞాన విజ్ఞాన నాశనం. యథా అహంకారः, కోపः, క్రోధः, एतानि सर्वाणि कानि सन्ति, कारणानि सन्ति. कस्य निमित्तं, ज्ञानस्य विज्ञानस्य नाशनस्य. अतः ज्ञान विज्ञान नाशनम అనేటువంటిది సాధనమైనటువంటి ఉపకరణాన్ని తెలియచేస్తుంది అత్ర ఇది భావ. స్పష్టం వా? అత్ర క్రియా నాస్తి. నాశనం ఘ్రాణమిత్యుత్ర క్రియా నాస్తి, సాధనం ఇది భావः స్వీకరణీయः. ఇతోపి పశ్యంతు. అధికరణార్థే ఆసనం ఆస్యతే. అత్ర ఆసనం వయం సర్వేపి ఉపవిష్టవంతः. కుత్ర? కేచన సోఫా मध्ये उपविष्टवन्तः, केचन आसन्दे उपविष्टवन्तः. पूजासमये वयम् अधः एकम् आसनं दर्भासनं कृत्वा उपविशामः. तत् ఆసనం ఇత్యుచ్యతే. కూర్చోవడానికి ఉపయోగపడేటువంటివి కుర్చీలు, సోఫాలు, ఏతాని సర్వాణి ఆసనాన్ని సంతి. కింటు ఇది ల్యుట్ కేవలం భావం స్వీకుర్మः, కూర్చోవడము ఇది వస్తుంది. ఆసనం ఇత్యుక్తే ఉపవేశనం ఇది. కింటు అత్ర ఆసనం ఇది ఆస్యతే
అస్మిన్ దీని యందు కూర్చుంటారు అంటే కూర్చోవడానికి ఆధారమైనటువంటిది ఇది భావ. ఆస్యతే అత్ర అస్మిన్ ఇది ఆసనం. పఠనం అంటే పఠతి ఇది పఠనం, పశ్యతి ఇది దర్శనం, కరోతి ఇది కరణం ఇది భావः. किन्तु आसनम् इत्युक्ते उपवेशनम् इत्यर्थः अपि अस्ति. द्वितीयमस्ति उपवेशनार्थं यत् स्थानम् आधारः अस्ति, కూర్చోవడానికి ఆధారమైనటువంటిది ఆసనం. తస్య వ్యుత్పత్తిः కథం భవతి ఇత్యుక్తే ఆస్యతే అత్ర అస్మిన్ ఇది ఆసనం. అత్ర పశ్యంతు అధికరణం ఆధారः ఇత్యర్థः. స్పష్టం? మహోదయ, పూజలో స్థిరాసనం కురు అంటాం కదా, అక్కడ అధికరణార్థం కాదు కదా మహోదయ? అధికరణార్థమే. దీన్ని నీకు సుఖాసనం చేసుకో, దీన్ని నువ్వు సుఖంగా కూర్చోవడానికి ఉపయోగపడేటువంటి ఆసనంగా చేసుకో అంటే దీంట్లో నువ్వు సుఖంగా కూర్చో అన్నా. ఆసనం ఏమైంది? ఆయన కూర్చోవడానికి స్థానమైనది. అత అస్తు మహోదయ. अग्रे बहुव्रीहि समासे लिट् प्रत्ययान्तः शब्दः अपि विशेष्यस्य लिङ्गं प्राप्नोति. बहुव्रीहि समासं वयं यत्र कुर्मः, यद्यपि पठनं लेखनं धावनम् इति भवति सामान्यपदानि, किन्तु बहुव्रीहि समासे यस्य सः, येन सः, यस्मै सः इति विग्रहवाक्यं भवति. तर्हि तत् किं भवति? व्यक्तिविशेषं बोधयति. तर्हि बन्धनम् अस्य अस्ति इति बन्धनः इत्यादिषु बन्धनं यद्यपि क्रिया अस्ति, बन्धनं यस्य समीपे भवति सः बन्धनः इति विशेष्यरूपं प्राप्नोति. विशेषणमिव पुंलिङ्गे, स्त्रीलिङ्गे, नपुंसकलिङ्गे च रूपाणि भवन्ति. अतः केवलं ल्युट् चेत् नपुंसकलिङ्गे, बहुव्रीहि समासे तत् विशेषम् अनुसृत्य पुंलिङ्गे चेत् पुंलिङ्गे, स्त्रीलिङ्गे चेत् स्त्रीलिङ्गे, नपुंसकलिङ्गे चेत् नपुंसकलिङ्गे च करणीयं. यथा उदाहरणं कर्म బంధనం, పనులు అనేటువంటి మన కర్మలు ఆచరించేటువంటి కర్మలు మనల్ని ఏం చేస్తాయి? బంధనాన్ని చేస్తాయి. సో మనందరికీ బంధనాలు ఏమిటి? కర్మలు. కర్మాణి బంధనాని అస్మాకం. అతః వయం సర్వేపి కే స్మః? కర్మబంధనాః స్మః. అంటే కర్మ చేత బంధింపబడినటువంటి వారం. ఏషః లోకః కర్మబంధః. కర్మబంధనం యస్య సహ కర్మబంధనః. వయం సర్వేపి కర్మబంధనాః. సంపూర్ణలోకః అపి కర్మబంధనః. కర్మ అనేటువంటి బంధనము కలది లేదు కలవాడు. బంధనః బంధనా ఇది స్త్రీలింగం. మహత్ అశనం. అశనం అంటే భోజనం, ఖాదనం, తినడం. మహత్ అశనం బాగా తినేవాడు. సహ కః భవతి? మహత్ భోజనం యస్య మహాశనః ఇది భవతి. బాగా కడుపు నుండి ఎక్కువగా తినేవాడు. రాక్షసాదయः. మహాశనः మహాపాప్మా భవతి, నామ పాపభాక్ భవతి. శరీరార్థం యదపేక్షితం తావత్ ఖాదనీయం, అధికం న ఖాదనీయం ఇది భావः. మహాశనः ఇత్యుక్తే మహత్ అశనం యస్య జీవస్య భవతి సహ జీవः రామः, కృష్ణः, గోపాలः, గోవిन्दः, సురేशः एते सर्वेपि महाशनः राक्षसः इत्यपि अर्थं वयं वक्तुं शक्नुमः. ते अधिकं खादन्ति इत्यर्थः. इदानीं पश्यन्तु, बन्धन इति बन्धनमिति क्रियापदं भावम्, अशनं भोजनम् इति क्रिया. किन्तु यदा वयं समासं कृतवन्तः पुंलिङ्गे कर्मबन्धनः, स्त्रीलिङ्गे कर्मबन्धना, नपुंसकलिङ्गे कर्मबन्धनं. महाशनः पुंलिङ्गे, महाशना स्त्रीलिङ्गे, महाशनम् इति नपुंसकलिङ्गे च रूपाणि भवन्ति विशेष्यस्य रूपानुसारम् इति तात्पर्यम्. स्पष्टम्? अत्र कस्यापि सन्देहः अस्ति? महोदय, पाठे यानि ल्युट् प्रत्ययान्तानि दत्तानि तेषु अधिकरणार्थे के सन्ति?
पुनः करणार्थे के सन्ति बहुव्रीहि समासः कुत्र साध्यं कथं जानीमः? उत्तमः प्रश्नः। एतत् सर्वमेव अभ्यासः भवति। भवन्तः एकवारं पठन्ति चेत् पठनं दर्शनं लेखनम् इति क्रिया यत्र अस्ति सामान्यक्रिया, किन्तु साधनरूपेण वर्णनमस्ति। यथा उक्तवन्तः घ्राणम् इत्युक्ते आघ्राणमिति अपि अर्थः अस्ति, किन्तु इदं मम घ्राणम् इति न मुक्कु अंटाम्। अत्र मुक्कु इत्यर्थे क्रिया नास्ति, तर्हि तत्र कः अर्थः अस्ति इत्युक्ते घ्राणार्थम् उपयुक्तं साधनं घ्रायते अनेन इति घ्राणं। सो तत्र किमस्ति? साधनार्थे अस्ति। एतानि पदानि अस्माभिः अन्वेष्टव्यानि। यतः साधनं करणमिति एवमेव तृतीयमस्ति किं ल्युडन्तं समासे बहुव्रीहिसमासे ल्युडन्तं विरलतया भवन्ति। आहत्य 100 पदानि भवन्तः पश्यन्ति चेत् द्वित्राणि पदानि एतादृशप्रयोगार्थं भवन्ति, किन्तु नियमः अस्ति, तदर्थं वयं ज्ञातवन्तः। लोके अधिकतया प्रयोगः लिट् भावार्थे एव भवति। जीवनम् अत्र अस्ति, पश्यन्तु अग्रे जीवनम् इत्यादि पदानि सन्ति सर्वत्र। सामान्यतया अस्मिन् पाठे लिट् भावार्थे एव दत्तमस्ति। कारणम् अग्रे पठामः इति कारणेन लिट् प्रयोगः भावार्थे एव दत्तः अस्ति, अधिकरणार्थे वा करणार्थे वा न प्रयुक्तः। धन्यवादः महोदय। अग्रे चलामः। अत्रत्यानि कृदन्तरूपाणि सङ्गृह्णीत। एतद् भवन्तः गृहकार्यं कर्तुं शक्नुवन्ति वा? पाठयामि। यदि सन्देहः अस्ति भवन्तः अग्रे पठन्तु। अत्र अग्रे अन्तिमपङ्क्तिः अस्ति एका, पश्यन्तु। यद्यपि एतयोः श्लोकयोः बहवः दोषाः सन्ति, तथापि अत्यन्तं प्रसिद्धौ इति लुडन्तरूपाणि बहूनि सन्ति इति चेतोः अत्र उदाहृतौ। अत्र उपरितनश्लोकद्वयं यद्वयं दत्तवन्तः तत्र कतिचन दोषाः सामान्यरूपेण वयम् अवगन्तुं न शक्नुमः। तादृश लघु लघु भावदृष्ट्या अनन्तरं व्याकरणदृष्ट्या अल्पदोषाः सन्ति, तथापि अस्माकं लोके प्रसिद्धत्वात् अत्र दत्तमस्ति इति भावः। ज्ञानं विज्ञानसहितम्। इदानीम् अस्माभिः पठनीयमस्ति सन्नन्ताः। एतस्मिन् विषये अहं किञ्चित् वदामि। यथा अदितिः इति अस्ति काचित् महिला, देवानां माता। तर्हि अदितेः पुत्राः भवन्ति आदित्याः। अदितेः पुत्राः आदित्याः। एवमेव दितेः पुत्राः, दितिः इति तस्य भगिनी, सा राक्षसानां माता अस्ति। दितेः पुत्राः के भवन्ति? दैत्याः भवन्ति। विनता अस्ति, विनतायाः पुत्रः भवति गरुडः, वैनतेयः। एतानि पदानि तद्धितान्तपदानि इति वयं वदामः। किं तद्धितान्तपदानि? तस्य पुत्रः, तस्य बन्धुः तस्मिन् ग्रामे तिष्ठति। यथा विजयवाटिकायां ये भवन्ति विजयवाडीयाः, आन्ध्रप्रदेशे ये भवन्ति आन्ध्रीयाः, भारते ये भवन्ति ते भारतीयाः। एवं सामान्यशब्दात् समासः न, अपि तु विशिष्ट अर्थेषु वयं प्रत्ययान् कुर्मः, ते भवन्ति तद्धितप्रत्ययाः। यथा धातोः वयं कृतप्रत्ययान् कुर्मः, पठति, पाठकः, पठनं, पठित्वा, एतानि सन्ति कृदन्तानि। तथा सामान्यशब्देभ्यः अपि तद्धितप्रत्ययाः इति केचन भवन्ति। एवमेव धातूनां कृते विशेषधातु अर्थं बोधयितुं तत्र सनादिप्रत्ययाः केचन सन्ति। सन्, यङ्, यङन्त्, यङ् लुगन्त्
इति प्रत्ययाः सन्ति तान् प्रत्ययान् कुर्मः चेत् धातोः विशेषः अर्थः भवति इति। तर्हि कः अर्थः इत्युक्ते प्रथमश्लोकं पश्यन्तु। धर्मक्षेत्रे कुरुक्षेत्रे समवेताः युयुत्सवः योद्धुम् इच्छन्ति इति युयुध्यन्ति। पश्यन्तु, योद्धुम् उत्सहन्ते, ये युद्धं कर्तुम् अत्यन्तमिच्छन्ति, युयुत्सन्ति, क्षम्यतां, युयुत्सन्ति इति रूपं भवति। नाम युद्धं कर्तुम् इच्छन्ति इत्यर्थः। अपरमेकम् उदाहरणं पठितुम् इच्छन्ति पिपठिषन्ति, गन्तुम् इच्छन्ति जिगमिषन्ति, पातुम् इच्छति पिपासते। पिपासा इति शब्दं वयं जानीमः खलु, तत्र अस्ति रूपं पातुं, जलं पातुम् इच्छति इति पिपासते। एतानि रूपाणि सन्ति। अत्र इच्छार्थे सन् प्रत्ययः, पुनः पुनः करोति, पुनः पुनः भवति, एतत् कार्यं बोभवीति। नाम एकमेव कार्यं पुनः पुनः भवति, तर्हि बोभवीति, भवति, पुनः पुनः भवति इत्यर्थः। एवं बहवः प्रत्ययाः सन्ति। एतेषाम् आधारेण एकस्यैव धातोः नूतन अर्थानपि वयं निर्मातुं शक्नुमः। यथा प्रथमं पश्यन्तु जागरूकतया। धर्मक्षेत्रे कुरुक्षेत्रे समवेताः युयुत्सवः इति श्लोकः। धर्मक्षेत्रे, धर्मस्य यद् स्थानमस्ति नाम युद्धक्षेत्रं, तत् कुत्र अस्ति इत्युक्ते कुरुक्षेत्रे। कुरुक्षेत्रमिति स्थाने तद् धर्मस्य स्थानमस्ति, युद्धक्षेत्रमस्ति। तस्मिन् समवेताः, समवेताः इत्युक्ते एकत्र आगताः। कीदृशाः सन्ति ते? युयुत्सवः, युयुत्सुः इति शब्दः। योद्धुम् इच्छति इति युयुत्सति इति क्रियापदम्। అలా ఇష్టపడే వ్యక్తిని యుయుత్సుహు అంటాం. ముముక్షుహు అంటే మోక్షం ప్రాప్తుం ఇచ్చతి సహ ముముక్షుహు. అగ్రే కర్తుం ఇచ్చతి చికీర్షుహు, ద్రష్టుం ఇచ్చతి దిదృక్షుహు అనేటువంటిది కర్త అనే అర్థంలో సన్నికి ఉ అనే ప్రత్యయం చేస్తాం. అప్పుడు యుయుత్సుహు, యుయుత్సూ, యుయుత్సవః. రూపాన్ని పశ్యండి. గురుః, గురు, గురవః. దాని అర్థం ఏమిటి? యుద్ధము చేయడానికి ఇష్టపడుతున్న వ్యక్తులు. యుయుత్సతే అంటే యుద్ధాన్ని చేయడానికి ఇష్టపడుతున్న వారు. క్రియాపదం, ఇష్టపడుతూ ఉన్నవారు. యుయుత్సు అంటే వ్యక్తులు. ఎవరైతే యుద్ధం చేయడానికి చాలా ఉత్సాహంతో ఉన్నారో అటువంటి కౌరవులు, పాండవులు. ఇది ప్రథమ శ్లోకస్య. ద్వితీయ శ్లోకం. దృష్ట్వేమం స్వజనం కృష్ణ యుయుత్సుం సముపస్థితం. హే కృష్ణ, మమ పురతః జనాः సంతి. एते के सन्ति? स्वजनाः. एकैकः अपि मम स्वजनः अस्ति, न वारु. बहुवचने, अत्र एकवचने दत्तमस्ति. दुर्योधनः अपि मदीयः, द्रोणाचार्यः अपि मदीयः, भीष्मः अपि मदीयः, एवं सर्वेपि मदीयाः एव, मम जनाः एव सन्ति. एतं स्वजनं दृष्ट्वा हे कृष्ण युयुत्सुं समुपस्थितं. योद्धुम्, अत्र तुमुन् प्रत्ययः अस्ति. किमस्ति? तुमुन् प्रत्ययः. युध्यति इति क्रियापदं, तत्र युयुत्सते, युयुत्सति इति सन्नन्तं. युयुत्सुः पुंलिङ्गंलो कर्ता అనర్థము. యుయుత్సుం, యోద్ధుం అంటే యుద్ధము చేయడానికి ఇష్టపడుతూ. ఇది తుమున్ ప్రత్యయः అస్తి. యుద్ధము చేయడము కొరకు వచ్చిన వారై ఉన్నారు. వీళ్ళందరి కోరిక ఏమిటి? యుద్ధం కర్తుం ఇచ్చంతి. తాదృశాः ఉపస్థితాः सन्ति. तान् दृष्ट्वा मम शरीरं कंपते इति वदन्नस्ति सः. युयुत्सति, युयुत्सते, अत्र सन् प्रत्ययः. युयुत्सुः सन्
प्लस उ आवश्यकं चेत् लिखन्तु सन् प्लस उ युयुत्सुं युध धातुः सन् प्रत्ययः प्लस तुमुन् प्रत्ययः एवम् अस्ति क्रमः अत्र। अग्रे तृतीयं पादं पश्यन्तु कुर्यात् विद्वान् तथा असक्तः चिकीर्षुः लोकसंग्रहं। विद्वान् तथा कुर्यात् कथम् असक्तः వేటి మీద కూడా అటాచ్మెంట్ లేకుండా అంటే వేటికి అతుక్కుపోకుండా అసక్తः సక్తः ఇత్యుక్తే ఇదాनीम् एतद् मम गृहम् एतद् मम धनम् एतद् मम वस्त्रम् इति संगः సంగః एव सक्तः इति अर्थः। వాటి మీద అనురక్తి లేకుండా లోకసంగ్రహం చికీర్షుః లోకసంగ్రహం కర్తుం ఇచ్చుః కర్తుం ఇచ్చతి చికీర్షతి లట్లకారం చేయడానికి ఇష్టపడుతున్నాడు చికీర్షతి ఇష్టపడుతున్నటువంటి వ్యక్తి చికీర్షుః ఇష్టపడడము చికీర్షా పునవదాన్ని కర్తుం ఇచ్చతి ఇది విగ్రహవాక్యం కురు ధాతుః సన్ ప్రత్యయः చేత్ చికీర్షతి లిఖन्तु కురు ప్లస్ సన్ ఈజ్ ఈక్వల్ టు చికీర్షతి ఇక్కడ చికీర్షుః అని ఉన్నది అంటే కర్తుం ఇచ్చుః ఇష్టపడుతున్నటువంటి వ్యక్తి చికీర్షుః ఇతోపి ఉదాహరణ వదామి పాతుం జలం పాతుం ఇచ్చుః పిపాసుః మోక్షం ప్రాప్తుం ఇచ్చుః ముముక్షుః భోక్తుం ఇచ్చుః बुभुक्षु इदानीम् एतस्य क्रियार्थं वदामः कर्तुम् इच्छा चिकीर्षा पातुम् इच्छा पिपासा द्रष्टुम् इच्छा मोक्षं प्राप्तुम् इच्छा मुमुक्षा समीचीनम् एवं भेदाः सन्ति यद्यपि सन् प्रत्ययः एव अग्रे अन्येपि प्रत्ययाः योजिताः सन्ति। चतुर्थम् आरुरुक्षोर्मुनेर्योगं कर्म कारणम् उच्यते। आरुरुक्षोः आरोढुम् इच्छुः आरुरुक्षोः मुनेयोगम् अत्र एतदेकवारं दृष्ट्वा अग्रिमकक्षायां वदामि। पञ्चम उदाहरणं पश्यन्तु सरलम् जिज्ञासुरपि योगस्य शब्दब्रह्मा इति वर्तते। जिज्ञासुः ज्ञातुम् इच्छति जिज्ञासते ज्ञातुम् इच्छुः जिज्ञासुः ज्ञातुम् इच्छा जिज्ञासा పిపాసా బుభుక్ష ఇవ జిజ్ఞాసా అంటే తెలుసుకోవాలి అనేటువంటి కోరిక। జిజ్ఞాసుః अपि योगस्य शब्दब्रह्मा इति वर्तते इति श्लोकस्य अर्थः। एतेषु ये शब्दाः सन्ति सर्वत्र अत्र किमस्ति सन् प्रत्ययः एव अस्ति। तस्य उदाहरणं पश्यन्तु युयुत्सवः योद्धुम् इच्छवः इष्टपडुतुन्नटुवन्टि मनुषुलु ఇది విశేషణ పదం। యుయుత్సుం యోద్ధుం ఇచ్చుః యుయుజ్జుః యుయుత్సుః తం క్షమ్యతాం ఇక్కడ తుమున్ ప్రత్యయము అదే రూపం ఉంటుంది। ఇక్కడ కర్త ఎవరైతే యుద్ధము చేయడానికి ఇష్టపడుతూ ఉన్నారో ఆ వ్యక్తిని ఇత్యర్థः। ఆరురుక్షోః ఇత్యుక్తే ఆరోఢుం ఇచ్చుః ఆరురుక్షుః उकारान्तः तस्य आरुरुक्षोः इति रूपं भवति। अनन्तरं ज्ञातुम् इच्छुः जिज्ञासुः इति क्रमः। तर्हि एतावता वयम् आरम्भे पठितवन्तः सन् प्रत्ययः कथं भवति इति। भवन्तः एतां कथां पठित्वा आगच्छन्तु। अग्रिमपाठं वयम् अनन्तरकक्षायां पठामः। सम्यक्। इदानीम् अस्माभिः एकवारं प्रश्नपत्रविषये किञ्चित् चर्चा करणीया अस्ति। कुर्मः वा? इदं गतवर्षस्य प्रश्नपत्रम्। एतदहं PDF कृत्वा प्रेषयामि, चिन्तां न कुर्वन्तु भवन्तः।
प्रथमं किं पश्यन्तु, दशवाक्येषु रेखाङ्कितं पदं शुद्धं कृत्वा वाक्यं पुनः लिखत। प्रथमं दशवाक्यानि भवन्ति। तत्र अत्र भवद्भिः भाषाशुद्धिविषये अवधानं क्रियते। दशवाक्यानां शुद्धीकरणं भवति। प्रथमं यथा सीता श्रीरामेण सह अवदत्, दोषः अस्ति अत्र? श्रीरामम् अवदत्, श्रीरामं प्रति अवदत्, प्रति अपि न आवश्यकं, श्रीरामम् अवदत्, समीचीनं। श्रीरामेण सह अवदत् इति किमर्थं न भवति? along with Rama she told. अत्र श्रीरामः कर्मपदम्, अतः द्वितीया एव भवति। गमनं पठनम् इत्यादिषु सह भवति। కలిసి ఉండడం ఎక్కడ? వెళ్ళడము, చూడడంలో, మాట్లాడడంలో అతనిని చెప్పడం ఇది అవదత్ ఇది రామः कर्मपदमेव अस्ति, न तु सहयोगे तृतीया। अत्र सह इति प्रयोगः एव अशुद्धः अस्ति। अतः किं करणीयं? रामः सीता रामम् अवदत् इत्येव शुद्धं। पाण्डवानां कः बलवत्तरः? किमर्थं तमः? पाण्डवानाम् इति बहुवचने सन्ति, तत्र तमप् भवति, तरप् न भवति। तरप् द्वयोः, तमप् बहूनां। भवान् घटपटौ आनयतु। घटपटम् आनयतु। एवम्। अतः अत्र किमस्ति? द्वन्द्वसमासः अस्ति। एवं द्वादशवाक्यानि भवन्ति। द्वादशवाक्येषु दशवाक्यानि भवद्भिः लेखनीयानि। द्वयं न लिखन्ति चेदपि समस्या नास्ति। अस्तु, इदानीं द्वितीयं प्रश्नं पश्यामः। द्वितीयः प्रश्नः अस्ति एतत्, पञ्चसमस्तपदानि विलिख्य समासनाम लिखन्तु। अत्र विग्रहवाक्यं दत्तं भवति। विग्रहवाक्यस्य आधारेण समस्तपदं तत्र कः समासः इति द्वयमपि लेखनीयं। प्राप्ता विद्या यं सः, प्राप्तविद्या कः समासः? सुन्दरं। समानाधिकरण बहुव्रीहि। अविद्यमानम् अपत्यं यस्य सः, नै बहुव्रीहि समासः। विग्रहवाक्यं अनपत्यः। अनपत्यः नै बहुव्रीहि अंడి। अन्नां समाहारः, सप्ताहः सप्ताहः समीचीनं। समाहारः। ज्ञानम् एव सम्पत्तिः। ज्ञानसम्पत्तिः। अवधारणा। मात्रा सदृशः, तृतीया तत्पुरुषः। भूतबलिः पंचमी तत्पुरुषः। चतुर्थी खलु? चतुर्थी कదండి। अत्रैव पुनः समस्तपदानाम् एकैकम् उदाहरणं तदीयं विग्रहवाक्यञ्च लिखतु। अत्र समासः दीयते, तस्य आधारेण भवद्भिः एकम् उदाहरणं लेखनीयं। चतुर्थी तत्पुरुषसमासः, तस्य देशहितं भवतः सम्यक् कर्तुं शक्नोति। अव्ययीभावसमासः, इतरेतरद्वन्द्वः, अवधारणपूर्वपदकर्मधारयः, द्विगुसमासः, व्यधिकरणबहुव्रीहि। अत्र षट् दीयन्ते। षट्सु पञ्चानां भवद्भिः किं लेखनीयं? विग्रहवाक्यं लेखनीयं, समस्तपदमपि लेखनीयम् इति क्रमः। एकैकस्य अङ्कद्वयं भवति। द्वितीयप्रश्ने विग्रहवाक्यस्य आधारेण समस्तपदं समासनाम लिखन्ति चेदपि एकैकस्य अङ्कद्वयं। द्वितीयभागे पञ्चपदानां पञ्चसमासानाम् उदाहरणं तस्य विग्रहवाक्यञ्च दातव्यं भवति। तदानीमपि एकैकस्य अङ्कद्वयं। तत्रापि एकं छाय्स् ऐच्छिकं भवति, अत्रापि एकम् ऐच्छिकं भवति। षट्सु पञ्च एव लेखनीयानि उत्तराणि। स्पष्टं खलु? एतत् प्रश्नद्वयं समाप्तं। कति अङ्काः समाप्ताः? 10 10 10 30 अङ्काः समाप्ताः। अतः समाप्तं।
अत्र भवन्तः 30 प्राप्नुवन्ति एव 30 मध्ये 30 प्राप्नुवन्ति। तृतीयः प्रश्नः, अत्र सन्धिविच्छेदः कृतः भवति। सन्धिं कृत्वा तस्य अन्यदेकम् उदाहरणं लिखन्तु। जागृते प्रश्नः पठनीयः। पञ्चसन्धीन् कृत्वा तस्य समानम् उदाहरणम् अन्यदपि एकं लिखता इति अस्ति। पश्यति ईश्वरः, कः समासः भवति? पश्यति प्लस् ईश्वरः, पश्यति ईश्वरः। तत्र एकम् उदाहरणम् अपि दातव्यं। राम प्लस् आलयः, रामालयः। तथा एकैकस्य समस्तपदस्य सन्धिविच्छिन्नपदस्य सन्धिः करणीयः, एकम् उदाहरणं दातव्यम्। अत्रापि अङ्कद्वयम् भवति। 6 भवन्ति, 6 5 एव लेखनीयानि। अत्र द्वितीयः भागः अस्ति। तृतीयप्रश्ने द्वितीयः भागः आ। अत्र प्लस् इति नास्ति खलु महोदय? प्लस् इति न लेखनीयं प्रश्नपत्रे। पश्यति प्लस् ईश्वरः इति नास्ति महोदय। कुत्र नास्ति? प्रश्ने महोदय, पश्यति ईश्वरः इति पृथक् पृथक् अस्ति, प्लस् इति नास्ति। सन्धिं करोतु, अनन्तरम् एकम् उदाहरणं च ददातु। पश्यति ईश्वरः पृथक् अस्ति, योजनीयं। पश्यति ईश्वरः एवं कवीश्वरः उदाहरणम् एकं पुनः दातव्यम्। एवं क्रमः। यदि शक्नुवन्ति सन्धिनामापि लिखन्तु, सम्यक् भवति। पश्यति ईश्वरः दीर्घसन्धि, पश्यति ईश्वरः दीर्घसन्धिः, कवि ईश्वरः कवीश्वरः, समाप्तम्। एवं लिखामः चेत् स्पष्टम्। इदानीं सन्धि नाम दीयते, तदाश्रित्य भवद्भिः किं करणीयम्? उदाहरणं दातव्यं। पञ्चसन्धीनाम् एकम् उदाहरणं दत्त्वा विवृण्वन्तु। प्रकाराः अपवादाः च न अपेक्षिताः। उदाहरणार्थं लोपः विसर्गः एकवारं भवति, एकवारं न भवति, तत् सर्वं न लेखनीयं। विसर्गस्य लोपः एकवारं, सकारः एकवारम्, एवं क्रमः अस्ति खलु, तत्सर्वं न आवश्यकं। लोपः इत्यस्य एकम् उदाहरणम्। आचार्याः अत्र, आचार्या अत्र, विसर्गस्य लोपः जातः अस्ति, तावदेव दातव्यम्। अत्र प्रकाराः अपवादाः न योजनीयाः इति तात्पर्यं। नाम मुख्यसमासस्य उदाहरणं दीयते चेत् पर्याप्तम्। अनुनासिकसन्धिः समवेताः युत्सवः अस्ति खलु महोदय? समवेता युत्सवः शक्यते, विसर्गस्य लोपः। एवं जस्त्वसन्धिः, गुणसन्धिः। अत्र प्रश्नपत्रं बहु पूर्वं लिखितमस्ति, टङ्कने दोषाः सन्ति। भवन्तः जागरूकतया दोषः अस्ति इति कृत्वा दोषं लिखन्ति चेत् भवतामेव अङ्काः गच्छन्ति। जस्त्वसन्धिः एवं भवति वा महोदय? विसर्गानन्तरं मृदुव्यञ्जन अस्ति इति लेखनीयं खलु महोदय? न, तत्सर्वं लेखनीयम्। उदाहरणं अच्छा, उदाहरणं विवृण्वन्तु। सत्यं, विवरणमपि किञ्चित् दातव्यम्। अत्र समवेताः युयुत्सवः इत्यत्र दीर्घानन्तरं विसर्गः अस्ति, अनन्तरं यर्वर्णः अस्ति, अतः विसर्गस्य लोपः जातः।